ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 29 पाठः अथवा 29 पाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः मयट् च इति। तत्र हेतुमनुष्येभ्यः अथवा हेतुमनुष्यवाचकेभ्यः शब्देभ्यः तथागतः इत्यस्मिन् अर्थे मयट् इति प्रत्ययः अपि भवति। अतः तत्र क्रमशः उदाहरणानि सममयं, विषममयं, देवदत्तमयम् इत्यादीनि उदाहरणानि दृष्टानि। ततः परं प्रभवति इति सूत्रं पठितं। ततः प्रभवति इत्यस्मिन् अर्थे यथाविहितं प्रत्ययो भवति इति तस्य अर्थः दृष्टः। हिमवतः प्रभवति हैमवती गङ्गा इति हैमवती इत्यस्य रूपस्य सिद्धिः कृता यथाविहिते अणिसति। ततः सूत्रं पठितं विदूराण्यः इति। विदूर इति शब्दात् विदूरात् प्रभवति इत्यस्मिन् अर्थे वैदूर्यः इति रूपं साधितं। वैदूर्यः मणिः इति तस्य विशेष्यमपि दृष्टं। तदनन्तरम् अन्यः अर्थः तत्र आरब्धः तद्गच्छति पथिदूतयोः इति। इत्यस्मिन् अर्थे तत्र प्रथमान्तात् प्रातिपदिकात् यथाविहितं प्रत्ययाः भवन्ति। तत्र सृग्नं गच्छति स्रौघ्नः पन्थाः अथवा स्रौघ्नः दूतः, स्रौघ्नः इति इति उदाहरणं साधितं। विशिष्टः अर्थस्तु अत्र दृष्टः एव। तदनन्तरम् अभिनिष्क्रामतिद्वारम् इति सूत्रं पठितम्। अभिनिष्क्रामतिद्वारम् इत्यस्मिन् अर्थे अत्र तद् इत्यस्यापि अनुवर्तनं भवति। तद् अभिनिष्क्रामतिद्वारम् इत्यस्मिन् अर्थे यथाविहितं प्रत्ययो भवति। सृग्नम् अभिनिष्क्रामतिद्वारं, स्रौघ्नं कान्यकुब्जद्वारं, नाम इदं कान्यकुब्जद्वारं स्रौघ्नं द्वारं वर्तते इति अर्थभेदेन इदमपि उदाहरणं सम्भवति। ततः अधिकृत्य कृते ग्रन्थे इति सूत्रं पठितं। तद् अधिकृत्य कृते ग्रन्थे नाम तद् इत्यस्यापि अत्र अनुवर्तनं भवति इति कृत्वा तत्र यथाविहितं प्रत्ययो भवति अस्मिन् अर्थे तत्र उदाहरणं दृष्टं। शारीरकम् अधिकृत्य कृतः ग्रन्थः शारीरकीयः इति तत्र पठितम्। ततश्च शारीरकं भाष्यम् इत्यपि प्रयोगः भवति अभेदेन लक्षणया अभेदसम्बन्धस्थापनेन इत्यत्रापि कश्चन विचारः अस्माभिः कृतः। तदनन्तरं शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्चः इति सूत्रं पठितं। नाम तत्र अधिकृत्य कृते ग्रन्थे इत्यस्मिन् अर्थे एतेभ्यः शब्देभ्यः तत्र छप्रत्ययो भवति। अतः शिशूनां क्रन्दनं शिशुक्रन्दः, तमधिकृत्य ग्रन्थः शिशुक्रन्दीयः इति एकम् उदाहरणं साधितं। यमस्य सभः यमसभं भवति। तत्र अस्य शब्दस्य क्लीबत्वं तु निपातनात् भवति। अतः यमसभम् अधिकृत्य कृतः ग्रन्थः यमसभीयः इति एकम् उदाहरणं। द्वन्द्वस्थात् तदधिकृत्य कृते ग्रन्थे इत्यस्मिन् अर्थे किरातार्जुनीयम् इति रूपं साधितं। तत्र इन्द्रजननादिगणे पठिताभ्यां शब्दाभ्यामपि एकमेकं रूपं साधितम्। इन्द्रजननादिगणः आकृतिगणः इत्यपि दृष्टम्। इन्द्रजननीयं विरुद्धभोजनीयम्। इन्द्रजननम् अधिकृत्य कृतः ग्रन्थः इन्द्रजननीयं।
विरुद्धभोजनम् अधिकृत्य कृतः ग्रन्थः विरुद्धभोजनीयम् इत्यपि तत्र अस्माभिः दृष्टम्। कृतः ग्रन्थः अथवा कृतं पुस्तकम् इति वा तत्र नपुंसकलिङ्गे एवं वा तत्र अवगन्तव्यम्। ततः अर्थान्तरं नाम अभिनवः अर्थः अग्रे आरब्धः अस्माभिः सोऽस्य निवासः इति। सः अस्य निवासः इत्यस्मिन् अर्थे तत्र प्रथमान्तात् प्रातिपदिकात् यथा विहितं प्रत्ययाः भवन्ति। सृग्नः निवासः अस्य इति स्रौघ्नः इति तत्र उदाहरणम् अस्माभिः दृष्टम्। व्याख्यायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। अस्मिन् अर्थे प्रथमान्तात् प्रत्ययाः स्युः इत्यर्थः। अग्रे यत्र सन्तुष्यते सः निवासः नैव सन्तुष्यते इति न सम्प्रत्युष्यते, नाम सम्प्रति यत्र उष्यते यत्र वासः क्रियते सः निवासः भवति इति भाष्यं। भाष्ये निवासो नाम कः इति तस्यापि निर्वचनं कृतं वर्तते इति। समीचीनम्। कोऽपि क्वापि गत्वा अन्यत्र गत्वा निवासं करोति, एवं खलु। परन्तु मम निवासः तु तद्भिन्नस्थलं दर्शयति इति कथयति। यथा कश्चन केरले निवसति, कथयति अहं तु मम निवासः तु हिमाचले अस्ति, तथा वक्तुं न शक्यते। सम्प्रति यत्र निवासः अथवा सम्प्रति यत्र उष्यते सः निवासः इति उच्यते इति भाष्यकाराः कथयन्ति। समीचीनम्। इति एतावान् विषयः गते पाठे 29 पाठे अस्माभिः पठितः। अधुना तावत् तद्धितेषु शैशिकप्रकरणस्यास्य 30 पाठः भवति आरब्धः। अस्मिन् 30 पाठे अग्रिमं सूत्रं पठनीयं वर्तते। तच्च वर्तते एवम्। अभिजनश्च इति। तत्र सूत्रे द्वे पदे स्तः। अभिजनः इति एकं पदं, च इति अपरं पदम्। सोऽस्य निवासः इत्यस्मात् सूत्रात् सोऽस्य इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतों समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अनुवर्तते। व्याख्याता तु कथयति सः इत्यनुवर्तते, नाम सः सोऽस्य निवासः इत्यस्मात् सः इत्येव अनुवर्तते। अस्तु पश्यामः। कथयति पूर्ववद्व्याख्येयम्, अर्थात् सूत्रार्थः पूर्ववत् कर्तव्यः। कः सूत्रार्थः तर्हि कर्तव्यः? तत्र सः इति यद् अनुवृत्त्या लब्धं तर्हि तत् प्रथमं पदं परिगण्यते। तर्हि प्रथमान्तात् तच्च प्रथमायां विभक्तौ वर्तते, अतः प्रथमान्तादेव अत्र प्रत्ययाः भवन्ति इति तु निश्चप्रचम्। तर्हि सः अस्य अभिजनः अस्ति इत्यस्मिन् अर्थे, नाम एषः अस्य अभिजनः अथवा नाम अमुकस्य स्थलस्य अथवा स्थलविशेषस्य अभिजनः वर्तते इत्यस्मिन् अर्थे तत्र यथा विहितं प्रत्ययाः भवन्ति इति अस्य सूत्रस्य अर्थः अस्माभिः ज्ञेयः। तर्हि इदानीं जिज्ञासा स्यात् भवतां, को नाम अभिजनः? एवं खलु। तत्र कश्चन जनविशेषः, वंशविशेषः, कुलश्रेष्ठ विशेषः, जन्मभूमिविशेषः, ख्यातिविशेषः अपि अभिजनपदवाच्यः भवति। विशिष्य तु उदाहरणे स्पष्टीभविष्यति। तर्हि तत्र
उदाह्रियते। किं कथयति, व्याख्यात्रा तु किमुक्तं, पूर्ववद्व्याख्येयम्। अस्तु, किं कथयति अग्रे, यत्र पूर्वैः उषितं सः अभिजनः इति भाष्यम्। एवम् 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 एतेन स्पष्टता जायते। नाम अभिजनो नाम कः? नाम अस्माकम् अपेक्षया यत्र अस्माकं पूर्वे आसन्, पूर्वजाः वा आसन्, तैः यत्र उषितं सः अभिजनः भवति। एवं खलु, यत्र मम पूर्वजैः उषितम्, अहं वर्तमाने मम निवासः अन्यत्र अस्ति, तर्हि अहं वर्तमाननिवासं मदीयम् अभिजनः इति वक्तुं न शक्नोमि। मम पैतृकस्थलं यत्र वर्तते, मम प्राक्तनाः वंश्याः यत्र आवासं निवासं कृतवन्तः, सः मदर्थम् अभिजनः भवति। अतः पृच्छामः खलु, कोऽपि जनः भवतः इति चेत् हिमाचलप्रदेशः, हरियाणाप्रदेशः, केरलप्रदेशः, कर्णाटकप्रदेशः इति वदामः। अन्यत्र वर्तमाने स्थिताः सन्तोपि तथा वदामः। तस्य कृते एव वयमेवं पृच्छामः, कुतः भवान् मूलतः? अस्तु, तर्हि मूले उदाहरणं दत्तं, सृग्नः अभिजनः अस्य सृग्नः। यदि कस्यचित् अभिजनः नाम कस्यचित् पूर्वैः सृग्ने उषितं, तर्हि तर्हि सः जनः सृग्नः भवति, यतः तस्य अभिजनः सृग्नः अस्ति। तर्हि तत्तत् प्रातिपदिकात्, नाम तस्मात् प्रातिपदिकात् अत्र यथा विहितत्वेन अणप्रत्ययः भवति, सृग्नः इत्येव रूपं भवति। व्याख्याता अग्रे कथयति, यत्र स्वयम् इति। तत्र मूले पश्यन्तु किं कथयति मूलकारः। यत्र स्वयं वसति सः निवासः, तदेव भेदं दर्शयति। यत्र पूर्वैः उषितं सोऽभिजनः इति विवेकः, तद् व्याख्यायां, नाम भाष्ये एवम् उक्तं, तद् व्याख्यायाम् अस्माभिः दृष्टमेव। कथयति, उदाहृतभाष्यस्य अयमर्थः इति भावः। भाष्ये यः विचारः कृतः, तं विचारं भवन्तः एवम् अवगच्छन्तु। यत्र स्वयं वसति सः निवासः, वयं यत्र स्वयं निवसामः। यत्र पूर्वैः उषितं, यत्र अस्माकं पूर्वजैः उषितं वर्तते, सः अभिजनः। आम्, यदि तु स्वयमपि तत्रैव अहं वसन् अस्मि, यत्र मम पूर्वे अपि उषितवन्तः, तर्हि सः निवासोऽपि अस्ति मम कृते, सः अभिजनोऽपि अस्ति इत्यपि तत्र विवेकः कर्तव्यः। अयमेव भेदः तत्र निवासः अभिजनः इत्यनयोः मध्ये भवति। सम्यक्, एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते, आयुधजीविभ्यश्चः पर्वते इति। समीचीनं। तत्र पदपरिचयं प्राप्नुमः। आयुधजीविभ्यः इति एकं पदं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तं तद्भवति। छः इति प्रथमान्तं पदं भवति। पर्वते इति सप्तम्यन्तं पदं भवति। सम्यक्। आयुधजीविभ्यः इत्यस्य विग्रहः कथं कर्तव्यः इति चेत्, आयुधैः जीवितुं शीलं येषां, सुप्यजातो निस्ताच्छील्ये इत्यनेन प्रकृतिणिनि प्रत्ययः भवति। आयुध इति उपपदे सति जीवधातोः। आयुधैः जीवितुं शीलं येषां ते आयुधजीविनः अग्रे पठिष्यते। नाम तत्सूत्रं कृत्सु कृदन्तेषु पठिष्यते इत्यर्थः। तेभ्यः आयुधजीविभ्यः पञ्चम्यन्तम् इदं पदं भवति, पञ्चमी विभक्तेः बहुवचनान्तं भवति। प्रकृतिचतुर्थी आयुधजीविभ्यः इत्यत्र पञ्चमी इत्युक्तं मया, पञ्चमी नास्ति प्रायः चतुर्थी अस्ति। अस्तु,
अर्थविवरणेन स्फुटीभविष्यति। कश्चन व्याख्याता तादर्थ्ये चतुर्थी इति कथयति। अस्तु, ज्ञास्यते। अस्तु, प्रकृते किम् अनुवर्तते तत् पश्यामः। अभिजनश्च इत्यतः अभिजनः, सोऽस्य निवासः इत्यतः सः, अपि च अस्य इत्यनयोः अनुवर्तनं, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण् समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अत्र अनुवर्तते। सम्यक्। तत्र व्याख्याता किं कथयति पश्यामः। पर्वतात् इति पाठान्तरं नाम भोः आयुधजीविभ्यः छः पर्वतात् एवमपि सूत्रपाठे पाठः दृश्यते अस्य सूत्रस्य। अग्रे कथयति अभिजनशब्दादिति। मूले सूत्रार्थं पश्यामः। आदौ पर्वतवाचिनः शब्दः कीदृशः अपेक्षितः? पर्वतवाची। पर्वतवाचिनः प्रथमान्तात् कस्यां विभक्तौ विद्यमानः अपेक्षितः? प्रथमायाम्। अभिजनशब्दात् प्रथमान्तात् अभिजन नाम तत्प्रथमान्तं पर्वतवाचि सत् अभिजनवाचकमपि स्यात्। कथयति अभिजनशब्दात् अस्य इत्यर्थे, अभिजनशब्दात् अस्य इत्यर्थे छः स्यात्। एवं खलु? नाम प्रथमान्तात् पर्वतवाचकात् शब्दात् सोऽस्य अभिजनः इत्यस्मिन् अर्थे छ प्रत्ययः भवति। परन्तु निष्पन्नेन उदाहरणेन आयुधजीविनाम् अर्थः गम्यमानः स्यात्। नाम एषा व्यवस्था आयुधजीविभ्यः वर्तते, आयुधजीविनां कृते वर्तते। आयुधैः जीवन्ति ये ते आयुधजीविनः। एवं खलु? अग्रे कथयति अभिजनदेशवाचिन इत्यर्थः। व्याख्याता अग्रे कथयति आयुधजीविनः अभिधातुमिति शेषः इति। नाम इदं सूत्रम् आयुधजीविनः अर्थस्य अभिधानं करोति, तस्य अर्थस्य स्फोरणं करोति। नाम यद्रूपं निष्पन्नं भविष्यति तेन कश्चन आयुधजीवी अवगन्तव्यः सत्सु उक्तेषु सर्वेष्वपि अर्थेषु। सोऽस्य अभिजनः इत्यर्थः अपेक्षितः खलु? पर्वतवाचकश्च सः शब्दः भवेत् यस्मात् प्रत्ययः विधातव्यः इत्यपि अर्थः अपेक्षितः खलु? एषापि अत्र अपेक्षा अस्ति खलु? कथयति सूत्रे क्रियार्थोपपदस्य इति चतुर्थी। सम्यगेव तर्हि आयुधजीविभ्यः इत्यत्र या चतुर्थी उक्ता सा क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्यनेन सूत्रेण सिद्ध्यति। तच्च सूत्रम् अस्माभिः कारकेषु पठितम्। एवं खलु? क्रियार्थः क्रिया उपपदं यस्य तस्य स्थानिनः अप्रयुज्यमानस्यापि तूनः कर्मणि चतुर्थी स्यात्। फलेभ्यः याति इति तत्र उदाहरणं पठितमासीत् खलु? फलानि आहर्तुं याति इत्यर्थः। नमस्कुर्मो नृसिंहाय, नृसिंहम् अनुकूलयितुम् इत्यर्थः। एवं खलु? अतः अत्र कथं विग्रहः कर्तव्यः? आयुधजीविभ्यः इत्यस्य पदस्य इति चेत् आयुधजीविनः अभिधातुम्, आयुधजीविभ्यः एवं रीत्या तेन सूत्रेण अत्र चतुर्थी विभक्तिः अस्माभिः अवगन्तव्या इति उक्तवान्। समीचीनम्। ततः
उदाह्रियते हृद्गोल इति। कथयति पर्वतविशेषोऽयं। मूले पश्यन्तु, हृद्गोलः पर्वतोऽभिजनः येषाम् आयुधजीविनां ते हृद्गोलीयाः इति। एवं खलु? नाम हृद्गोलः इत्याख्यः पर्वतविशेषः एव अभिजनः वर्तते, येषाम् आयुधजीविनां ते आयुधजीविनः हृद्गोलीयाः इत्युच्यन्ते। सम्यक्। तर्हि हृद्गोल इति प्रथमान्तात् प्रकृतसूत्रेण छ प्रत्ययः। हृद्गोल छ, तस्य स्थाने इ आदेशः, हृद्गोल ईय भत्वात् लकारोत्तरवर्तिनः आकारस्य लोपः, हृद्गोल ईय मेलनेन हृद्गोलीय, ततः सुप्रत्ययः सस्य ऋत्वे सर्गे सति हृद्गोलीयः इति रूपं तत्र भवति सिद्धम्। सम्यक्। अग्रे प्रत्युदाहरणं प्रस्तौति। आयुध इति किं? ऋक्षोदः पर्वतः अभिजनः येषां ते आर्क्षोदाः द्विजाः इति। व्याख्याता तत्र कथयति ऋक्षोद इति अयमपि पर्वतविशेषः, परन्तु प्रकृते एते आयुधजीविनः न वर्तन्ते। ऋक्षोदः पर्वतः अभिजनः येषां द्विजानाम्, एवं खलु? ते एते द्विजाः आर्क्षोदाः भवन्ति। कुतः? ऋक्षोद इति शब्दात् तत्र अण् औत्सर्गिकः अण् प्रत्ययः एव भवति, छ प्रत्ययः न भवति। सम्यक्। कुतः? यतः एते द्विजाः आयुधजीविनः न वर्तन्ते, आयुधैः न जीवन्ति। आयुधैः जीवनं कर्तुम् एतेषां शीलं नास्ति, अतः तादृशः अर्थः अपि अत्र नास्ति। यद्यपि ऋक्षोद इति शब्दः पर्वतवाचकः, सोऽस्यभिजनः इत्यपि अर्थः वर्तते अत्र, परन्तु आयुधजीविनः एते न वर्तन्ते इति कृत्वा प्रकृते छ प्रत्ययोऽपि न भवति, अणेव भवति, औत्सर्गिकः अण्, सोऽस्यभिजनः इत्यस्मिन् अर्थे। अतः ऋक्षोद अण् आदिवृद्धि, ऋस्थाने आर् इति वृद्धिः भवति, आर्क्षोद अ, यस्य चित्तनेन भत्वात् अलोपः, आर्क्षोद अ, आर्क्षोद। बहुवचने जसि सति आर्क्षोदाः इति रूपं सिद्धं भवति। प्रकृते यलोपसन्धिद्वारा, यलोपसन्धिकार्यद्वारा आर्क्षोदा द्विजा इति श्रूयते। सम्यक्। तर्हि पश्यन्तु, हृद्गोलः इत्यपि कश्चन पर्वतः अस्ति, ऋक्षोदः इत्यपि कश्चन पर्वतः अस्ति। अस्माभिः द्वयोः कयोश्चित् पर्वतयोः नामापि अत्र ज्ञातं। क्व एतौ पर्वतौ तदर्थं तु भौगोलिकदृष्ट्या ऐतिह्यं ज्ञातव्यम्। अस्तु। इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं भवति षण्डिकादिभ्यो ञः इति। सूत्रे द्वे पदे स्तः। षण्डिकादिभ्यः अपरं पदं ञः। षण्डिकादिभ्यः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। ञः इति प्रथमान्तं भवति। तत्र षण्डिकः आदिः येषां ते षण्डिकादयः नाम कश्चन गणः वर्तते, तेभ्यः ञः प्रत्ययो भवति इति सूत्रस्य अर्थः। परन्तु अन्ये के विशिष्टाः अत्र अर्थाः
अपेक्षिताः इति चेत् तदर्थं किं किम् अनुवर्तते तद् द्रष्टव्यं। व्याख्याता कथयति सोऽभिजनः इत्यर्थे प्रथमान्तेभ्यति शेषः, अर्थात् तत्र सोऽस्य निवासः इत्यस्मात् सः इत्यनुवर्तते, अभिजनश्च इत्यस्मात् जनः इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण समर्थानां प्रथमाद्वा शेषे इत्यादिकमपि सर्वमपि अत्र लभ्यते। समीचीनम्। तर्हि अत्र सूत्रार्थः क्रियते। किं तदेव कृतः व्याख्यात्र सोऽभिजनः इत्यर्थे प्रथमान्तेभ्यः तत्र ञः इति प्रत्ययः भवति, परन्तु केभ्यः प्रथमान्तेभ्यः? षण्डिकादिगणे पठितेभ्यः प्रथमान्तेभ्यः इत्यर्थः। तर्हि षण्डिकादिगणे के शब्दाः पठिताः भवन्ति इति चेत् तस्य गणस्य पाठः एकवारं कर्तव्यः। तत्र शब्दाः एवं सन्ति: षण्डिक, सर्वसेन, सर्वकेश, शक, शट, रक, शङ्ख, बोध एते शब्दाः षण्डिकादिगणे पठिताः भवन्ति। समीचीनम्। उदाह्रियते: षण्डिकः अभिजनः अस्य षाण्डिक्यः इति। षण्डिक इत्याख्यं विशेषः देशविशेषो वा यस्य निवासः अथवा अभिजनः वर्तते। अभिजननिवासयोश्च भेदः अस्माभिः पूर्वं स्फुटीकृत एवं खलु। तर्हि तत्र षण्डिक इति शब्दात् ञ प्रत्ययः आदिप्रति षाण्डिक य भत्वात् अलोपः षाण्डिक य षाण्डिक्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति षाण्डिक्यः इति रूपं सिद्धं भवति। एवमेव तत्र अन्येपि शब्दाः दृश्यन्ते। सर्वसेनः अभिजनः अस्य सार्वसेन्यः, सार्वकेश्यः, शाक्यः, शाट्यः, राक्यः, शाङ्ख्यः, बौद्ध्यः इत्यादीनि अपि रूपाणि तस्य गणस्य अन्यान् शब्दान् स्वीकृत्य अस्माभिः साधयितुं शक्यन्ते। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवम्: सिन्धुतक्षशिलादिभ्योऽणयम् इति। अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। सिन्धुतक्षशिलादिभ्यः इति एकं पदं भवति, पञ्चमी विभक्तेः बहुवचनान्तं भवति। अणयम् इति प्रथमा विभक्तेः द्विवचनान्तं भवति। तत्र सिन्धुश्च नाम विग्रह, सिन्धुश्च तक्षशिलाश्च, सिन्धुतक्षशिले ते आदिः येषां, ते सिन्धुतक्षशिलादयः एवं खलु। तेभ्यः सिन्धुतक्षशिलादिभ्यः। समीचीनम्। बहुव्रीहिसमासः भवति। अणच अञ्च अणयम्। समीचीनं। प्रकृते गणद्वयं सम्भवति। एकः सिन्ध्वादिगणः वर्तते, अपरः तक्षशिलादिगणः वर्तते। तयोः गणयोः के शब्दाः सन्ति तेषां गणानां पाठमपि करिष्यामः, परन्तु अत्र किं किम् अनुवर्तते, सूत्रार्थश्च कः, तत् आदौ पश्यामः। प्रकृते अभिजनश्च इत्यस्मात् सूत्रात् अभिजनः इत्यनुवर्तते। सोऽस्य निवासः अस्मात् सूत्रात् सोऽस्य इति अनुवर्तते। ततश्च
प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण समर्थानां प्रथमाद्वा शेषे इत्यादिकमपि सर्वम् अत्र अनुवर्तते। एवं खलु प्रकृते यथासङ्ख्यं सम्बन्धः ज्ञेयः। तन्नाम सिन्धुहादिगणः एकः गणः, द्वितीयः गणः तक्षशिलादिगणः वर्तते। द्वौ गणौ स्तः प्रत्ययौ अपि, द्वौ स्तः कौ अण अपि च ऐ। तर्हि सिन्धुहादिगणे पठितेभ्यः शब्देभ्यस्तु अण इति प्रत्ययः भविष्यति। तक्षशिलादिगणे पठितेभ्यः शब्देभ्यश्च ऐ इति प्रत्ययः भविष्यति इति तत्र सिद्धान्तं पुरस्कृत्य सूत्रार्थं पश्यामः चेत् अवगमनं भवति समग्रतया। किं कथ्यते सूत्रार्थे? सिन्ध्वादिभ्यः अण नाम सिन्ध्वादिगणे पठितेभ्यः शब्देभ्यः अण इति प्रत्ययो भवति। तक्षशिलादिभ्यः ऐ स्यात् उक्ते अर्थे, नाम सोऽस्य अभिजनः इत्यस्मिन् अर्थे एतौ प्रत्ययौ क्रमशः भवतः इत्यर्थः। समीचीनं। तर्हि उदाहरणसिद्धेः प्राक् अत्र उभयोरपि गणयोः ये शब्दाः पठिताः तान् शब्दान् सकृत् पश्यामः। सिन्धुहादिगणे तावत् सिन्धु, वर्ण, मधु, मत, कम्बोज, साल्व, काश्मीर, गन्धार, किष्किन्धा, उरसा, दरद, दर्द, गन्धिका एते शब्दाः दृश्यन्ते। तक्षशिलादिगणे तक्षशिला, वत्सोद्धरण, कैर्मेदुर, ग्रामणी, छगल, क्रोष्टुकर्ण, सिंहकर्ण, संकुचित, किन्नर, काण्डधार, पर्वत, अवसान, बर्बर, कंस एते शब्दाः तक्षशिलादिगणे दृश्यन्ते। समीचीनम्। इदानीम् उदाहरणं प्रविशामः। व्याख्याता उदाहरणस्य एव चर्चां कुर्वन्नस्ति। कथयति सिन्धुतक्ष, अग्रे कथयति सैन्धव इति। मूले उदाहरणं दत्तं खलु। सैन्धवः तत्र विग्रहं प्रदर्शयति। सिन्धुदेशविशेषः, अभिजनः अस्य इति विग्रहः। एवं खलु। सिन्धुः अभिजनः नाम यस्य पूर्वैः सिन्धौ नाम सिन्धुदेशे उषितं सः सैन्धवः भवति। अतः सिन्धु इति शब्दात् प्रकृते सिन्धुतक्षशिलादिभ्यो इत्यनेन सूत्रेण सिन्धुहादिगणे अयं शब्दः पठितः अतः अण प्रत्ययः भवति। सिन्धु अण आदिवृद्धिः, सैन्धु अ ओर्गुणः इत्यनेन गुणः, सैन्धो अ अवादेशः, सैन्धव अ सैन्धव सुप्रत्ययः सस्य ऋत्वविसर्गे सति सैन्धवः इति रूपं सिद्धं भवति। समीचीनम्। ततः अग्रिमम् उदाहरणं वर्तते तत्र मूले, नाम तक्षशिलासम्बद्धम् उदाहरणं वर्तते। किं? तक्षशिलानगरी अभिजनः अस्य ताक्षशीलः। एवं खलु। तर्हि प्रकृते तक्षशिला इति शब्दात् ऐं प्रत्ययः, सिन्धुतक्षशिलादिभ्योऽणयं, सिन्ध्वादिभ्यः एव अण, तक्षशिलादिभ्यस्तु ऐं भवति इत्यर्थः। एवं खलु। अतः तक्षशिला ऐं इत्यवस्थायां ञत्वात् आदिवृद्धिः, ताक्षशिला अ। एवं खलु। तत्र लकारोत्तरवर्तीयः आकारः, तस्य आकारस्य
लोपः भवति, आदिवृद्धिश्च, आदौ आदिवृद्धिः ततः यस्य इत्यनेन लोपः। ताक्ष नैव, ताक्ष दीर्घः ईकारः नास्ति, ह्रस्वः ईकारः अस्ति, शिला इत्यत्र। ताक्षशिल मेलनेन ताक्षशिला, ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति ताक्षशिलः इति उदाहरणं सिद्धं भवति। एवमेव अन्येऽपि शब्दाः अस्मिन् एतयोः गणयोः ये पठिताः वर्तन्ते तेभ्यः अणि सति ऐश्च सति, नाम तत्तद्गणात् अणि ऐं वा सति तानि तानि रूपाणि साधनीयानि। यद्यपि अणिसत्यपि इमानि रूपाणि साधयितुं शक्येरन्, ताक्षशिला इत्यादीनि, परन्तु स्वरे विशेषः, ञित्स्वरः अत्र अपेक्षितः इति कृत्वा तक्षशिलादिगणे पठितेभ्यः शब्देभ्यः ऐं इति विहितः। समीचीनम्। इति एतावान् विशेषः भवति एतत् सूत्रगतः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं। कथयति तत्र, नाम अग्रे ग्रन्थे मूले तुदीसलातुरवर्मतीकूत, पुनः पठामि, तुदीसलातुरवर्मतीकूचवाराढक्थण्ढिञ्यकः। प्रकृतसूत्रविषये पाठभेदः अपि दृश्यते, प्रबलः पाठभेदः अत्र अस्ति। पाठः एवमपि अस्ति अत्र, किं, तुदीशलातुरवर्मतीकूचवाराढक्थण्ढिञ्यकः, नाम क्वचित् तुदि इत्यत्र ह्रस्वः उकारः श्रूयते, क्वचित् तूदी, दि इत्यत्र तु सर्वत्र दीर्घः ईकारः एव दृश्यमानः अस्ति। मम सविधे यः पाठभेदः, ये पाठाः वर्तन्ते तेषु। पुनः सलातुर् इत्यत्र दन्त्यः श्रूयते, सकारः, परन्तु बहुत्र अत्र तालव्योऽपि वर्तते, शकारः। तूदीशलातुर् एवमपि पाठः दृश्यते, तुदीसलातुर् इत्येवमपि पाठः तत्र दृश्यते। समीचीनम्। अत्र पदविभागः कर्तव्यः। तत्र तुदीशलातुर्, तत्र अहं प्रकृते, या टीका मम सविधे अस्ति, अथवा बालमनोरमानुसारिणं पाठमादाय एव विग्रहं वदामि। तुदीसलातुर्वर्मतीकूचवारात् इति पञ्चमी विभक्तेः एकवचनं भवति। द्वितीयं पदं भवति सूत्रे ढक्छण्ढञ्यकः इति प्रथमा विभक्तेः बहुवचनान्तं पदं भवति। कथं विग्रहः इति चेत् प्रथमस्य पदस्य आदौ विग्रहं कुर्मः। तुदी च सलातुरश्च वर्मती च कूचवारश्च, तुदीसलातुर्वर्मती कूचवारम् इति समाहारद्वन्द्वः अत्र भवति। तस्मात् तुदीसलातुर्वर्मती कूचवारात् पञ्चमी विभक्तेः एकवचनमिति उक्तमेव। ढक्चण्ढञ्यकः इत्यत्र कथं विग्रहः? ढक् च, क्षण च, ढञ् च, यक् च, ढक्छण्ढञ्यकः इतरेतरयोगद्वन्द्वः भवति। प्रथमाविभक्तेः बहुवचनान्तं भवति इति अस्माभिः ज्ञातमेव। प्रकृते अभिजनश्च इत्यस्मात् अभिजनः, सोऽस्य निवासः इत्यस्मात् सोऽस्य इति, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दीव्यतोण् समर्थानां प्रथमाद्वा शेषे, एते च सर्वेपि अनुवर्तन्ते। ततः सूत्रार्थः कर्तव्यः। व्याख्यातारं पश्यन्तु किं कथयति। तुदीसलातुर्वर्मति कूचवार एभ्यः प्रथमान्तेभ्यः ढक् क्षण ढञ् यक् एते स्युः अस्याभिजनः इति अर्थे। नाम प्रकृते यथासङ्ख्यं सम्बन्धः ज्ञातव्यः शब्देषु एषु। नाम प्रकृते पश्यन्तु, कति शब्दाः पठिताः वर्तन्ते। तुदी सलातुर् वर्मति कूचवार, चत्वारः खलु वर्तन्ते।
चत्वार एव च प्रत्ययाः वर्तन्ते। ढक्, छण्, ढक्, ढञ्, यक्। सम्यक्। तर्हि तुदीशब्दात् तु ढक् प्रत्ययः भविष्यति, सलातुर्शब्दात् छण् प्रत्ययः भविष्यति, वर्मदीशब्दात् ढञ् प्रत्ययः भविष्यति, कूचशब्दात् च यक् इति प्रत्ययः अत्र ज्ञेयः। समीचीनम्। एतावदेव उक्त्वा व्याख्यात्राविषयः उपसंहृतः, परन्तु उदाहरणानि अस्माभिस्तु साधनीयानि। तदर्थं मूलम् उपसरणीयं। किं तत्र उक्तं? प्रथमम् उदाहरणमुच्यते, तुदी अभिजनः अस्य तौदेयः इति। तत्र तुदी इति स्थानविशेषः तावदेव। सः अभिजनः नाम तत्र पूर्वैः यस्य पूर्वैः उषितं सः कः? तौदेयः इति भवति। तर्हि तुदी इति शब्दात् तुदी सलातुरु वर्मति कूचवारा ढक् छण्णय्यकः इत्यनेन सूत्रेण तत्र ढक् प्रत्ययः, तुदी ढक् कित्वात् ढस्य एयादेशः कित्वात् आदिवृद्धिः तौदी एया यस्येति चैत्यनेन दकारोत्तरवर्तिनः ईकारस्य लोपः तौदेया सुप्रत्ययः सस्य ऋत्विसर्गे सति तौदेयः इति रूपं सिद्धं भवति। एवं खलु। अग्रे शब्दः वर्तते सूत्रे सलातुर्, केषाञ्चन मते शलातुर् इत्यपि वर्तते। अतः तत्र उदाह्रियते सालातुरीयः। तस्मात् कः प्रत्ययः? छण् प्रत्ययः, द्वितीयः प्रत्ययः छण् प्रत्ययः, ढक् छण् छण्। तर्हि सलातुरः अभिजनः अस्य, सः सालातुरीयः। तत्र वर्तमाने पाकिस्तान् मध्ये भवति तत् क्षेत्रमिदानीं लाहौर् इत्युच्यते। वर्तमाने पाणिनेः अभिजनः भवति सः। पाणिनिः, महर्षिपाणिनिः ततः आसीत्, तस्य अभिजनः, तस्य पूर्वैः तत्र उषितं, सः तत्रत्यः। सम्यक्। अतः सलातुर् इति शब्दात्, केषाञ्चन मते शलातुर् इति शब्दात् छण् प्रत्ययः, छणणित् अतः आदिवृद्धिः भवति सालातुर, ईय भत्वात् अलोपः, सालातुरीय सुप्रत्ययः सस्य ऋत्विसर्गे सति सालातुरीयः इति रूपं सिद्धं भवति। ततः अग्रिमः शब्दः वर्तते वर्मती। वर्मती काचिन्नगरी, वर्मती अभिजनः अस्य, सः कः? वार्मतेयः। तत्र कः प्रत्ययः? ढक् छण् ढक्, तत्र ढक् इति प्रत्ययः। वर्मती शब्दात् ढकि सति ए आदेशः किति चैत्यनेन आदिवृद्धिः। एवं खलु। वार्मती एय भत्वात् ईलोपः, वार्मत् एय, वार्मतेय सुप्रत्ययः सस्य ऋत्विसर्गे सति वार्मतेयः इति रूपं सिद्धं भवति। सम्यक्। ततः वर्मति कूचवार इति अग्रिमः शब्दः अस्ति खलु। कूचवार। तर्हि तत्र कथं विग्रहः? कूचवारः अभिजनः यस्य। तर्हि कूचवारशब्दात् कः प्रत्ययः एतेन सूत्रेण? यक् इति प्रत्ययः। तर्हि कूचवार यक्। एवं खलु। यकः कित्वात् आदिवृद्धिः कौचवार य, रेफोत्तरवर्तिनः अकारस्य लोपः कौचवार्य, कौचवार्य सुप्रत्ययः सस्य ऋत्विसर्गे सति कौचवार्यः इति रूपं सिद्धं भवति। समीचीनम्। ततः अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। ततः अग्रिमं सूत्रम् इदानीम् अस्माभिः पठनीयं वर्तते। सूत्रं भवति एवं, भक्तिः इति। प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति, भक्तिः। तत्र व्याख्याता
ग्रन्थकारः मूले एव कथयन् अस्ति किम् सोऽस्य इत्यनुवर्तते। अस्मिन् सूत्रे एकमेव पदं भवति भक्तिः तावदेव। सोऽस्य इत्यस्य अनुवर्तनं भवति कस्मात् सोऽस्य निवासः इत्यस्मात्। अपि च प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण् समर्थानां प्रथमाद्वा एते सर्वेपि अत्र यथायथं लभ्यन्ते। एवं खलु। ततः प्रकृते सूत्रार्थः कर्तव्यः। तदर्थं मूले आदौ भक्तिशब्दस्य अर्थः द्रष्टव्यः। यः उक्तः वर्तते किं कथयति पश्यन्तु। तत्र भज्यते सेव्यते इति भक्तिः। एवं खलु। यद् भज्यते भज्यते अर्थात् भज भज सेवायाम् इति धातुः खलु भवति। भज्यते अपि च सेव्यते। या सा भक्तिः भवति इति। तर्हि तत्र उदाहरणम् अस्माभिः प्रस्तोतव्यं वर्तते। व्याख्याता सूत्रार्थं कथयन् अस्ति आदौ तदपि पश्यामः। किं कथयति सोऽस्य भक्तिः इत्यर्थे प्रथमान्तात् प्रत्ययाः स्युः इत्यर्थः इति सूत्रस्य अर्थः। उदाहरणं साधनीयं। सृघ्नः भक्तिः अस्य स्रौघ्नः इति उदाहरणं भवति। एवं खलु। यतः विहितं प्रत्ययाः भवन्ति इति उक्तमेव खलु। नाम प्रत्ययविशेषस्य निर्देशाभावात् अत्र औत्सर्गिकः अण औत्सर्गिकेन अणा एव खलु भाव्यम्। एवं खलु। अतः तत्र सृघ्नः भक्तिः अस्य नाम सृघ्नः येन भज्यते अथवा सेव्यते। सृघ्नदेशस्य सेवनं येन क्रियते तच्च सेवनं बहुविधरीत्या भवितुमर्हति। तत्र आवासेन वा तस्य उपभोगेन वा तस्य संवृद्ध्या वा कथञ्चित् वा तस्य शुश्रूषया वा अथवा तस्य सृघ्नदेशविशेषस्य स्थानविशेषस्य वा तत्र सेवया वा। अतः सृघ्नः भक्तिः अस्य इति स्रौघ्नः। सम्यक्। तर्हि सृघ्नशब्दात् औत्सर्गिकः अण् स्रौघ्नः इति रूपं सिद्धं भवति। सम्यक्। प्रकृते तु सर्वत्र नाम प्रसिद्धत्वात् सृघ्नशब्दः एव सारल्यत्वाच्च सृघ्नशब्दः एव गृहीतः वर्तते। परन्तु वयम् अन्यान् अपि शब्दान् आदाय वर्तमाने अपि एतादृशान् प्रयोगान् कर्तुं शक्नुमः। केरलं भक्तिः यस्य तत्र तस्य तस्मिन् अर्थे अपि यथा विहितं प्रत्ययं वयं कर्तुं शक्नुमः। कैरळः इति वा अथवा यथा यथं यः प्रत्ययः प्राप्तः भवति तस्य तत्र विधानं कर्तुं शक्नुमः। राष्ट्रं भक्तिः यस्य सः राष्ट्रियः तादृशः अपि अत्र अर्थः भवितुमर्हति। इति एतावान् विशेषः भक्तिः इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवम्। अचित्ताददेशकालाट्ठक् अचित्ताददेशकालाट्ठक् इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। अचित्तात् इत्यत्र पञ्चमी विभक्तिः एकवचनञ्च भवति। अदेशकालात् इत्यत्रापि पञ्चमी विभक्तेः एकवचनं भवति। ठक् इति प्रथमा विभक्तेः एकवचनान्तं भवति। समीचीनम्।
अचित्तात् एतस्य विग्रहः ज्ञेयः। न विद्यमानं चित्तं यस्मिन् अथवा अविद्यमानं चित्तं यस्मिन् तत् अचित्तं तस्मात् अचित्तात् बहुव्रीहि समासो भवति। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति विद्यमानः पुत्रः अपुत्रः इत्यादिषु यथा पठितं तद्वदत्रापि अस्माभिः ज्ञेयं। समासेषु खलु पठितं तद् वार्तिकम्। अनेकमन्यपदार्थे इत्यतः अनन्तरम्। अस्तु, अदेशकालात् इत्यपि खलु उक्तं। तस्य विग्रहः कथं? देशश्च कालश्च। देशकालं न देशकालम् अदेशकालं तस्मात् अदेशकालात्। एवं खलु समाहारद्वन्द्वगर्भनयतत्पुरुषसमासः भवति अत्र। क्व? अदेशकालात् इत्यत्र। समीचीनं। भक्तिः इत्यनुवर्तते सोऽस्य निवासः इत्यतः सोऽस्य इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दीव्यतोण् समर्थानां प्रथमाद् वा शेषे इत्यादिकं च सर्वम् अत्र अनुवर्तते। ततः सूत्रार्थं कथयति व्याख्याता। पश्यन्तु, देशकालव्यतिरिक्तात् चित्तात् अदेशकालात् इति खलु उक्तम्। अतः देशकालव्यतिरिक्तात् नाम देशकालभिन्नात् नाम देशकालवाचकशब्दाः ये न भवन्ति ते देशवाचकाः न भवेयुः, कालवाचकाः न भवेयुः, अपि च किमुक्तम् अप्राणिवाचिनः। नाम तादृशः अप्राणिवाचकः शब्दः अपेक्षितः यः देशवाचकः न भवतु कालवाचकोऽपि न भवतु। तादृशात् शब्दात् ठक् इति प्रत्ययः भवति। एवं खलु देशवाचकं कालवाचकं च यत् सुबन्तं न भवति अचेतनवाचकं नाम प्राणित्वं तस्मिन् न स्यात्। यतः चित्तं येषां भवन्ति केषां भवति चित्तं प्राणिनामेव भवन्ति खलु। अतः तादृशः अर्थः अत्र व्याख्यात्रा क्रियमाणः वर्तते। अप्राणिवाचिनः ठक् स्यात् उक्ते विषये नाम ठक् प्रत्ययो भवति उक्ते विषये। समीचीनम् इति सूत्रस्य अर्थः। अधुना उदाहरणं पश्यामः। उदाहरणं पश्यन्तु। अपूपाः भक्तिः अस्य आपूपिकः पायसिकः उदाहरणद्वयं दत्तम्। अपूपाः भक्तिः अस्य व्याख्याता तत्र कथयति सामान्याभिप्रायं भक्तिः इति एकवचनं वेदाः प्रमाणम् इतिवत्। अपूपाः भक्तिः नाम भक्तित्वं सर्वेषु अपि अपूपेषु वर्तते। अतः तद् भक्तित्वं पुरस्कृत्य भक्तिः इति एकवचनं प्रयुज्यते। कथं? यथा वेदाः प्रमाणम् इत्यत्र एकवचनत्वं प्रयुज्यते। वेदाः प्रमाणम् इत्यादिषु युक्त्या प्रयोगः साध्यते। नाम विशेष्यपदं तु वेदाः, तर्हि प्रमाणम् इति विशेषणम् एकवचनं कुतः? वा न वा? तर्हि तत्र युक्त्या साध्यते। तत्र नाम यल्लिङ्गं यद्वचनम् इत्यनेन नियमेन यद्यपि भाव्यं, परन्तु युक्त्या तत्र साध्यते। कथमिति चेत् तत्र प्रमाणं नाम प्रमितिकरणम् अथवा प्रमाकरणं। तच्च यावत् शब्दनिष्ठम् एकमेव भवति। अर्थात् वेदाः नाम शब्दः अथवा शब्दसमुदायः। तेषु शब्देषु तत् प्रमाणत्वम् अथवा प्रमितिकरणत्वम् एकमेव भवति। तदेकं प्रमितिकरणत्वम् आदाय एव प्रमाणम् इति एकवचनव्यवहारः क्रियते। तद्विवक्षाधीनं भवति। यदा प्रमितिकरणत्वस्य बहुवचनत्वेन विवक्षा भवति तदा बहुवचनत्वस्यापि प्रयोगः दृश्यते तत्र तत्र। समीचीनं। तद्वदेव प्रकृतेपि भक्तित्वं यद् वर्तते तद् अखिलेपि पूपे एकमेव, अखिलेपि अपूपे एकमेव।
अथवा अखिलेष्वप्यपूपेषु एकमेव। अतः तद् भक्तित्वस्य एकत्वं पुरस्कृत्य अपूपाः भक्तिः इति प्रयोगः क्रियते इति नैयायिकैः तत्र व्युत्पत्तिवादादिग्रन्थेषु युक्त्या साध्यते। वैयाकरणैः तादृशाः प्रयोगाः क्रियन्ते, विरलतया क्रियन्ते, परन्तु न च तत्र किमपि व्याकरणस्य सूत्रं भवति यत् आम् तेन एवं रीत्या एकत्वं प्रयुज्यते इति। एवं खलु। अतः युक्त्या एतादृशाः प्रयोगाः साध्यन्ते। अस्तु, प्रयोगः कः? अपूपाः भक्तिः अस्य। भज्यते सेव्यते इति भक्तिः इत्युक्तमेव। तर्हि अपूपाः सेव्यन्ते इत्यर्थः। नाम एतस्य सेव्याः अपूपाः वर्तन्ते। अतः अयं जनः आपूपिकः वर्तते। तर्हि अपूपशब्दात् अयमपूपशब्दः देशकालादिव्यतिरिक्तः वर्तते। देशवाचकोऽपि नास्ति, कालवाचकोऽपि नास्ति, अप्राणिवाचकश्च वर्तते। अस्मिन् प्राणाः न सन्ति, चित्तं नास्ति अस्मिन्, निर्जीवं तत्। एवं खलु। अतः अपूप इत्यस्मात् शब्दात् तत्र ठक् प्रत्ययः, अपूप ठक् आदिवृद्धिः, ठक् ठस्य इकादेशः, अपूप इक आदिवृद्धिः, आपूप इक पकारोत्तरवर्तिनः इकारस्य लोपः, आपूप इक आपूपिक सुप्रत्ययः सस्य रुत्वे विसर्गे सति आपूपिकः इति रूपं सिद्धं भवति। एवं खलु। ततः कथयति पायसिक इति कथयति पयो भक्तिः अस्य इति विग्रहः। नाम इदानीम् अस्य भक्तिः का? नाम भजनीयः सेवनीयः पदार्थः अधुना अस्य कः अस्ति? यदि पयः अस्ति तर्हि अयं कः अस्ति? पायसिकः। तर्हि पयस इति शब्दात् ठञ् सति इकादेश ठकि सति केन अचित्ताददेशकाला ठक् ठकि सति इकादेशे सति आदिवृद्धिः भवति। पायस इक पायसिक सुप्रत्ययः सस्य रुत्वे विसर्गे सति पायसिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः प्रत्युदाहरणं प्रस्तौति। किं कथयति? अचित्तात् किं दैवदत्तः। देवदत्तः तु चित्तवान् वर्तते, सः तु प्राणी वर्तते, सः तु अचित्तः नास्ति, तस्मिन् तु चित्तं वर्तते। अतः देवदत्तः भक्तिः अस्य इत्यस्मिन् अर्थे ठक् कर्तुं न शक्यते। तत्र भक्तिः इत्यनेन देवदत्तः भक्तिः अस्य इत्यस्मिन् अर्थे तत्र औत्सर्गिकः अण एव प्रवर्त्स्यति। अतः दैवदत्तः इति रूपं तत्र सिद्धं भवति अणिसति। अग्रिमं प्रत्युदाहरणं कथयति अदेशात् किं स्रौघ्नः। नाम देशवाचकः अपि सः न स्यात्। एवं खलु। सृघ्नशब्दः देशवाचकः अस्ति, अतः एतेन सूत्रेण ठक् न भवति। अतः गतसूत्रेण औत्सर्गिकः अण एव भवति, अतः स्रौघ्नः इत्युच्यते। अग्रिमं प्रत्युदाहरणं प्रस्तौति अकालात् किं ग्रैष्मः। कालवाचकः अपि सः शब्दः न स्यात्। ग्रीष्मशब्दः कालवाचकः, अचित्तः वर्तते, अङ्गीकुर्मः, परन्तु कालवाचकः वर्तते। अतः कालवाचकत्वात् प्रकृतसूत्रेण ठक् न भवति, परन्तु ग्रीष्मः भक्तिः अस्य इत्यस्मिन् अर्थे ग्रीष्मशब्दात् ठगेव ठग् न अणेव भवति। अतः अणिसति आदिवृद्ध्यादिकं विधाय ग्रैष्मः इति रूपं तत्र सिद्धं भवति इति एतावान् विशेषः वर्तते एतत् सूत्रगतः। अद्यतनपाठश्च अस्माभिः तावत् अत्रैव उपसंह्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
तद्धितेषु शैषिकप्रकरणस्यास्य अस्माकं क्रमे 30 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।